हरिः ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहत्सवमरुताः मातरः सुवञ्जापनो विजते कूजमायाः अग्निर्जिह्वामनवाः सूराचक्षासो विषवेणोतीवा अवशा गमन्निहा भद्रं कर्णेभिः शृणुयामदेवा भद्रं पश्येमाक्षाभिर्जयतराः स्थिरैरङ्गैस्तिष्ठोमापुंसस्तानो भिर्वसेमहि वहि जदायोः सतबिन्दुशरदो अन्तिदेवा चतरान्नश्चकरा जरसन् तनो नम पुत्रासो यथा पितरो भवन्ति मानो मदयारीरिगता युर्गन्त्योः आदितिर्यो आदितिरन्ताच्चावादितिर्माता सा पिता सा पुत्राः स्वेत्तेवा अदितिः पञ्चजना अदितिर्जातमातिर्जानितवोः शान्तिरन्तरिक्षको शान्तिः शान्तिरेव शान्तिः सा वा शान्तिरेधि यतो यतः समीहसे ततो नो अभयन् कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतु सिद्धस्य मनोभागाधिपतये नमः लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः मातृकमलेभ्यो इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो स्थानदेवताभ्यो सर्वे देवताभ्यो नमः सर्वे ब्राह्मणेभ्यो नमः एतत्कर्मः देवताभ्यो शुद्धश्रीमन्महागणाधिपतये नमः सुमुखैकधृतश्च कपिलो गजकर्णकः लम्बोदरस्य विकुटो विघ्ननाशो विनायक धूमकेतुर्गणाध्यक्ष बालचन्द्रो गजानन द्वादशानि नामानि यापने शृणुयादपि विद्यारम्भे विवाहे च प्रदेशे निर्गमे तथा संग्रामे सङ्कटेश्चैव विघ्नहर्तश्च जायते शुक्लां वर्धनं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीष्टसिद्ध्यर्थं पूजितो यासुरासुरैः सर्वबृहत् तस्मै गणाधिपतये नमः सर्वमाङ्गलमाङ्गल्ये शिवे सर्वाधिसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते सर्वदा सर्वकार्येषु राधिदेशाय मङ्गलम् ईशा हृदयो भगवान् मङ्गलाय तनो हरि तदेव लग्नो स्वदिनो तदेव तारा बलाच्च तबलं तदेव विद्या बलं तैव बलं तदेव
लक्ष्मीपते ते युगमस्मरामि लाभस्ते साक्त्यस्ते साक् कुलस्ते साम्पराजरः केशाविन्दो दृश्याम हृदयस्थो जनार्दनः वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा यत्र योगेश्वरः कृष्ण यत्र पार्थो धनुर्धरा तस्यैर्जोर्भूति धुरारी च निर्ममा स्मृति सकल कल्याणं भाजनं यत्र जायते पुरुषं च नित्यं प्रजाभिः शरणं हरे सर्वत्र कारेषु त्रयसी भुवनेश्वरा देवासना सिन्धु